राम मंदिर कर सेवय सारथी राम मंदिर कर सेवय सारथी प्रेम दी सारी दे राष्ट्र द भकुति प्रेम दी सारी दे राष्ट्र द विश्व गुरु विश्वे मरथि राम मन्दिर करसि सा गुरु विश्वगुरु विश्वेश गुरु मरथि प्रेमनि जनरुपल् बन्धु करुण सिवा हरिभक् जनरु इ बन्धु करुणी शिवात्सल्या तोर बन्धु सिरी देवि సహితిని సిరిదేవి భూదేవి సహితాని వర విఠలన్నా సేవి పసంత వర విఠలన్నా పూజీ విశ్వగురు విశ్వేశగురు విశ్వగురు విశ్వేశగురు విశ్వగరు విశ్వేశ

पर्याय नडसिद चन्द पञ्च बृन्दावनयतिदयदृद सञ्चिता धृ स्मरेन्दरीकाक्षं सभारश्रि हरस्मृतिस्सर्वविपत्तिकारिणी गुरुस्मृतस्सर्वसमृद्धिकारिणी अस्माकं सर्वेषां भगवद्भक्तानां करोनादिवैराणत्र सर्वत्र परिहारद्वारा वरणादित्यनिवृत्त्यर्थं प्रेमस्थितिहृदयादयायुरादैश्वर्यादिवृत्त्यर्थं श्रीपेदावरमठीशानां श्रीविश्वेशतीर्थश्रीपादानाम् प्रेरणया कर्तुम् अकर्तुम् अन्यथा कर्तुम् समर्थस्य श्री भारतीय रमण क्षेत्राणां सर्वदा श्री महाविष्णु अनुग्रह समर्पितं यथा शक्ति यथा मति भगवत भक्तैः साकं श्री विश्वेश तीर्थ श्री पादैः स्वप्न सूचित श्री विष्णु सहस्रनाम स्तोत्र पारायणं नाम प्रेम कृतं वयं सर्वे कुर्मः अनुज्ञां देहि श्री अनुष्टुप श्रीकृष्ण दिव्यसहस्रनामस्त्र महामंत्र भगवान्याष्ट श्री, श्री महाविष्णु श्री महा प्रसाद श्रीमहा पारायणे नमो भगवते वसुदेवाय विश्वाय नम ओ

ईश्वरो विक्रमक्रमः अनुत्तमो दुराधर्शः कृतघ्नः कृतिरात्मवान् स्तुरेशः शरणं शरमाविश्वरेताः प्रदभवः अहसंवत्सरो संवत्सरो व्याळः प्रत्ययः सर्वदर्शनः अतः सर्वेश्वरसिद्धःसिद्धिस्सर्वाधिरचितः वृषा कपिरमीयात्मा सर्वयोगविनिःस्रतः वसुरो वसुमनाः सत्यः समात्मा संहितः समः अमोघः वृषा कृतिः अमृतः शाश्वतस्थानुवररोहो महातपः सर्वगः सर्वविद्भुरविश्वक्सेनो जनार्धनः वेदो वेदविदो विङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षः कृता कृतः चतुरात्मा चतुर्व्यूहश्चतुरदंष्टश्चतुरभुजः ्राजिष्णुर्बोधनं भोक्ता सहिष्णुर्जगदादिजः विजयो देता विश्वयो नः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघश्युचिरूर्जितः अतीन्द्रः संग्रहः सर्वोद्धृतात्मानि यमः वेद्यो वैद्यस्तदा योगी न्द्र्यो महामायो महोत्सव महाबलह महाबुद्धर महावीरयो महाशक्तिर महाwidetildeह नरदेशव पुश्री मानमी आत्म मही भर्ता श्रीनिवासस तांग अनिरुद्धस आनन्दो गोविन्दो गोविदां पतिहि मरीचरदमनहं सुसु परद

कामः कामकृत्कान्तः कामः कामपृदः प्रपुः युगादिकृद्युगावरतो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्दजित इष्टो विशिष्टशिष्टेष्टशिखण्डी नभुषो वृषः क्रोधः क्रोधकृता विश्वपाहुरमीन्द्रः अच्युतः प्राणः प्राणरो अपापानिधिरतिष्ठ नमप्रमत्तः प्रतिष्ठितः स्कन्धस्कन्धधरोधुर्यो वरदो वायुवाहनः वासुदेवो बृहत्भानुरादिदेवः पुरन्दरः अशोकस्थारणस्थारशौरशौररुदनेश्वरः अनुकूलशतावरतः पन्दः अपापानिधिरधिष्ठ नमप्रमत्तः वरदो वा वासुदेवो बृहत्भानुरादिदेवः पुरन्दरः अशोकस्थारणस्थारशौरशौरजनेश्वरः अनुकूलश्रता वरतः पन्दः प्रमत्तः वा प्रतिष्ठितः स्कन्धस्कन्धरोनुरादिदेव पुरन्दरः अशोकस्थारणस्थारशौरशौरजेश्वरः अनुकूलशता वरतः पन्दः रधिष्ठ नमप्रमत्तः प्रतिष्ठितः स्कन्धस्कन्धधरोधृयो वरदो वा को महामखः नक्षत्रनेमिरनक्षत्रे क्षमक्षामः समीहनः यज्ञो मन्ये तस्य चतुःसत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुरदस्वमुखः सूक्ष्म सुघोषस्सुखसृहृत मनोहरोदितक्रोधो वीरवारविदारणः स्वापनस्वशो व्यापिनैकात्मा नैककर्मकृत का वत्सरो वत्सरो वत्सत्नगरभोधनीश्वरः धर्मकृद्धर्मकृद्धर्मी सदशक्षरमक्षरम् अभिज्ञाता सहस्रां चरभिधातकृतलक्षणः सत्तस्तत्सिंहो भूतमहेश्वरः हरिदेवो महादेवो देवेशो देवो ोपतरकोक्ता ज्ञानगम्यः पुरातनः शरीरीभूतभृत्थोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमपुरुजिः पुरुषक्रमः विनयोजयः सत्यसंयोशायः सत्त्व दीवो विनयिता साक्षी मुकुन्दोमितविक्रमः अम्बोनिधिरनन्तात्मा महोदतिशयोऽन्तकः अजो महारहस्वयोजितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधरमातृविक्रमः कृपज्ञो महर्षिः कपिलाचार्यः कृतज्ञोमेपतिः त्रिपदशो महाशृङ्गकृतान्तकृत महाबराहो गोविन्दश्येन कनकाङ्गली गुह्यो गभीरोगहनो गुप्तश्चक्रगदाधरः वेधास्वाङ्गोदितः कृष्णं गृढसङ्कर्षणोच्युतः वरुणो वारुणो लक्षः पुष्कराक्षो महामनः भगः भगानन्दि वनमाली हालायुतः आदित्यो जोतिर आदित्यसः हिष्णरगति सत्तमः सुधन्वा खण्डवरशर दारुणो द्रविणप्रदः दिवसप्रक्षरवदृद्द्या सुवाजस्पतिरयोनिगः प्रसमासा अनुत्तमरवर्णं येतदं विशक सन्यासकच्छमशान्तो निष्टाशांते परायणम् शुभांगशा स्रष्टा कोहितो गो गोपतर गोप्ता वृषभाक्षो वृष प्रियरतीवृत्ता क्षेम पृथिव श्रीवत्स वत्सा श्रीवास श्रीपतिश्रीमतांबर श्रीधर श्रीष्रीनिवास श्रीनिश्रीन श्रीधर श्रीक्रेय सक्ष संघशता नन्दनो नन्दर ज्योतय गणेशरः बुद्धितात्मा आत्मा सदकीर्तिसिन्न संशयः उदीर्ण सर्वत तत्त्व निरनीश शाश्वत स्थिरः पूषयो भूषणो सूत्र विशोक शोकनाशनः अर्चिशमान कुंभो विशद्धात्मा विशोदनम् अनिरुत्थो तथ्यता प्रत्यिन्न मिथिलित्राम कालने निहार धीरश्वरिशूरि त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामकालः अनिरदेशवष्णुरवीरोनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्म कृमविवरधनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाक्रम महातेजामहोरगः महाकृतरोमहायज महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणः प्रियः पूर्णः पूरयिता पुण्यपुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेतावसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सत्कृतिः सत्कृतिः सत्ता सत्भूतिः सत्परायणः शूरसेनो यजुःश्रेष्ठसन्निवासस्सुयामुनः भूता वासो वासुदेवः सर्वासुनिलयो नलः दर्पः दर्पतो तृप्तौ सुन्दरो धापराजितः विश्वमूर्तरमहामूर्तरदीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरौ व्यक्तशतमूर्तिश्शताननः एको नैकस्तवः कः किं यत्तत्पदमनुत्तमं लोकबन्धुरलोकनाथो माधवो भक्तवत्सलः सुवर्णो हेमाङ्गो वराङ्गस्तुन्दनाङ्गरी वीरः विषमः शून्यो धृतजीरचलचलः अमानि लोकस्वामी त्रिलोक सुमिधा मिधा सत्य सत्यमिधा धरा धरा तेरो ब्रशो दीदी धरा सर्वशास्त्रवर काम वरा प्रक्रहो निक्रहो विक्रो निकशंगो गताग्रता चतुरात्मा चत्रो भवस्थत्रो वेदविदेकपत समावरतो निवृत्तात्मा दुरुदयो दुरदिक्रमः दुर्लभो दृगमो दृगो दुरा वा सोतुरादिहा शुभाङ्गो लोकसारङ्गसुतन्तुस्तवरधनः इन्द्रकर्म महाकर्म कृतकर्म कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभस्सुलोचनः अर्को वा च सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुद कुंदल कुकुंदमृताशोमृतवप मुखा सुरत सित्रुद्रुतापन निग्रोधो दुंगरोधन सहस्रा सप्तजुह सहन अमूर्तिरन घोचिन्त भयकृत भयनाशन अनबृत्शस्तोण महान अतृत स्वधत स्वास्थ्य प्राग्वंशो वंशवर्धन भारभिर्कथितो योगियोगीशः सर्वकामदः आश्रमश्रमणक्षामसुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डोदमयितागमः अपराजितः सर्वसो नियमो यमः सत्त्ववां सात्विकः सत्यस्सत्यधर्मपरायणः अभिप्रायः प्रियाप्रीतिवर्धनः यहाय सगत रजोतस रचर होत भुक्ति पुहु रवरवरोचन सूर्य सविता विलोचना अनंतो होत भुक्त भोक्त सुखतो नीकतो कृता नरविन्नस सदा मरीशी लोकादिष्ठ नमद्भुत सनातना तनातम कपिले कपिरो ययः स्वस्तिद स्वस्ति कृष्णस्ति सस्ति भुक् सस्ति दक्षिणः अरौत्र कुण्डली चक्री वित्रम्युर्जित शासना शब्दादिकः शब्दशः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणक्षमिणाम्बरः विद्वप्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो दी वीरः रक्षणः सन्तो दीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्तितमन्युर्भयापः चतुरश्रोग जननो दनदन्मादर भीमो भीम पराक्रम आधार निलयोधात पुष्प सप्रदागर ऊर्धक सत्पताचार प्राणद प्रणव प्रण प्रमाण प्राण निलय प्राणभृत्ण जीवन तत्व तत्विदेकात्मा जन्म मृत्युचरा दिग भूर्भुवस्वस्थरुस्ता यज्ञभक्तिज्ञकृत्यग्निकृत्यज्ञ आत्मयो निःसम् सामगायनः देवकीनन्दनसृष्टा सतीश पापनाशनः शङ्कभृन्नन्दकीचक्रीचाङ्गागदातरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नम वनमाली वनमाली नारायणो वनमी गधीशारंगीशंकी चक्रीचनंदक श्रीमारायणो विष्णुवासुदेवभ वनमी गधीशारंगीशंक्रीचनंदकी श्रीमारायणो विष्णुवासुदेव भरक्ष वनमली वनमाली चक्रीचनंदकमाण विष्णुवासुदेवक्ष वनमल गधीशारंगीशंक्रीचनंदक श्रीमान्नारायणो विष्णुरुवासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नम इति श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं तत्तुलीं रामनामवरानने श्रीरामनामवरानन ॐ नमैति அச்சுத்தய நம அனன்ய நமவிய நம அச்சு நனந்தய கோவிந்தாய அச்சுதய அச்சுதாய நமவி அச்சுதய நனண்டய கோவிந்தாய ந अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः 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 अच्युताय नमः अनन्ताय नमः गोविन्दय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय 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 नमः अच्छुताय नमः अनन्ताय नमः गोविंदय नम अच्युताय नम अनताय नम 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 गोविंदय नम अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः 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 அச்சுத்தய நம அனித்தய நமவிந்தய நச்சு நம அனிந்தய நமவிய நச்சு நம அனித்தய நமவிய நச்சு நம அனித்தய நமவிய நச்சு நம அனன்ய கோவிந்தாய ந

श्रीराम दय राम दय दय राम राम श्रीराम दय राम दय जय राम राम श्रीराम दय राम दय जय राम राम श्रीरामदय राम दय दय राम राम श्रीराम दय राम दय दय राम राम श्रीराम दय राम दय जय राम राम श्रीराम दय राम दय दय राम राम श्रीरामदय रामदयदय राम दया राम श्रीरामदय रामदयदय राम श्री राम धुर्वारदेवारिनिकायकालं संसारसिन्धूरपञ्चकूलं कृष्णाप्रदत्ताक्षयसिन्धुकूलं भवार्णवस्योत्तरणानुकूलं तमलनीलं धृत हेममालं विश्वस्य मूलं विविधोरुलीलं भीष्मीविलोलं भी भुवनैकपालं भक्तालवालं प्रणमामि बालम् उलूखलं धामवरेण बध्वाकर्षन् भवान् भूमिरुहून्यपातयत् निभज्यपाशे च कलिं खलं हरे विभिन्द्यविद्या द्वयमद्य सद्यः अपारेक्षीरोधे पृथुमतनसंसादितसुधा हरर् नैवागृह्णाचुरसुमथितां किन्तु सुगवाम् पयः पायं पायं रुचिरनवनीतं च समदन् प्रपेदेनोत्तृप्तिं बत भगवतः पश्यत कृपां नमामि कृष्णं प्रविलुप्तृष्णं स्मरामि बालं मनसा सतालं भजामि देवं दुरितोखदावं दयाभिरामं दयितं निकामं पञ्चमी स्वीयपरयाय कृष्णसेवामहोत्सवे विश्वेशतीर्थयतिना नारचितं पद्यपञ्चकम् श्रीकृष्णार्पणमस्तु श्रीमध्वेशार्पणमस्तु